विनाशाय प्रशासनाय जलाधिनाथाय नमो नमस्ते। पापां पते वन्दाय नमः। लिंगे ध्यानार्थे पुष्पं समर्पयामि। चावलों से भगवान वरुण का आवाहन करेंगे। आवाहयामि ब्रह्मणा वन्दमानसे यजमानो अभिर्भिः अहेजमानो गंगा जी में चढ़ाइए। आयुः प्रमोदी वरुणाय नमः। आवाहन समर्पयामि। पुष्प का आसन चढ़ाएंगे। आसनार्थी पुष्पाणि समर्पयामि। सर्वोपचारार्थी गन्ध अक्षत पुष्पां गन्धर्वापरस्वां सोमो राजा शिवान् तस्मादमुच्यतः। आपां पते वरुणाय नमः। जलाधिनाथाय नमः। सर्वोपचारार्थे गन्धाक्षत पुष्पाणि समर्पयामि। धूपम् आघ्रापयामि। दीपं दर्शयामि। हरिः ओम। वनस्पतिगन्धाडगन्धोत्तमम् आग्रेयं सर्वदेवानां धूपं धूपदीपास्ते प्रक्षालनान्ते नैवेद्याम् अन्नपदे अन्नजनो दह्यस्मिनः प्रदातारन्धारिकपुरुषन्नो दह्यविपदे सञ्चतुष्पदेः। वरुणाय नमः। साङ्गाय सुविधाय व्यवस्थिताय समानाय भगवतो जलाधिनाथाय नैवेद्यं निवेदयामि। नैवेद्यान्ते ग्रासमुद्रा धेनुमुद्रा वत्समुद्रायां प्राणाय स्वाहा, पानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा, संव्यानाय स्वाहा। मध्ये मध्ये पानीयं जलं समर्पयामि। उत्तरापोषणीयार्थे जलं समर्पयामि। वरुणाय नमः। जगधर्मे आपां पते वरुणाय नमः। आपां पते वरुणाय नमः। निवेदयामि। उत्तरापूजनीयार्थे जलं समर्पयामि। भोगवासनार्थे ताम्बूलपत्रं समर्पयामि। ताम्बूलपत्रान्ते ऋतुफलं समर्पयामि। ऋतुफलान्ते प्रदक्षिणां समर्पयामि। ऋतुफलम। वरुणाय नमः। नमः। ये दिए से आरती करें। नीराजनाम् आरार्दिवपार्थिवकुन्द्रजः। विदुरकायनामभिः।